जय सूर्य भगवान। सूर्य देव जी का श्री सूर्य कवच का पाठ आरोग्यता और सौभाग्य देता है, हर आपदा से बचाता है, व्यक्ति के अंग प्रत्यंग की रक्षा करता है, संपूर्ण रूप से सौभाग्य, दिव्यता, यश और पराक्रम देता है। श्री सूर्य कवच पाठ शुरू करने से पहले हम आपको बता दें, हमारे प्राचीन धार्मिक शास्त्रों में ये वर्णित है कि हम जो भी कथा, मंत्र या स्तोत्र सुनते हैं उन्हें अधूरा नहीं छोड़ना चाहिए। ऐसा करना इनका अपमान माना जाता है, इसलिए सदैव पूर्ण आस्था के साथ इन्हें पूर्ण सुने। अथ श्री सूर्य कवचम शनुष्व मुनिशार्दूल सूर्यस्य कवचम शुभम श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीप्यमान मुकुटं सफुल्लमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीप्यमान मुकुटं सफुल्लमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीप्यमान मुकुटं सफुल्लमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीप्यमान मुकुटं सफुल्लमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः
सूर्य रक्षात्मक स्तोत्रम लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सफुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रम लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सफुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रम लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सफुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रम लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सफुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रम लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सफुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत्
शिरो में भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सफुल्लमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सफुल्लमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सफुल्लमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सफुल्लमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः
सुस्नातो यो जपेत समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीप्यमान मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीप्यमान मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीप्यमान मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीप्यमान मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीप्यमान मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः
घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ में सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो में भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ में सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो में भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ में सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो में भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ में सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो में भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ में सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति
शनुष्वमुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सफुल्लमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत् समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्वमुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सफुल्लमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत् समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्वमुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सफुल्लमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत् समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्वमुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सफुल्लमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत् समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्वमुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सफुल्लमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः
गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं
दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः
सूर्यरक्षात्मक स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मक स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मक स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मक स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मित्तुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मक स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो
शिरो में भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ में सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो में भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ में सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो में भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ में सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो में भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ में सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो में भास्करः पातु ललाटं मे मृत्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ में सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः
सुस्नातो यो जपेत समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति। शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः
घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति शनुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीपेमान् मुकुटं सपुनमकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः कंदो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्य रक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुसनातो यो जपेत् समज्ञोदिते सवस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति
शनुष्वमुनिशार्दूल सूर्यस्य कवचं शुभं श्रीरारोग्यदं दिव्यं सर्वसौभाग्यदायकं देदीप्यमान मुकुटं सपुटमकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे विद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मगिरिः पातु वन्दनं वेदवाहनः जिह्वां मे मानदः पातु कंठ मे सुरवन्दितः गन्धो प्रभाकरः पातु वक्ष पातु जनकप्रियः पातु पादो द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मक स्तोत्रं लिखित्वा भुजपत्रके दधाति यः करितस्य वशगः सर्वसिद्ध्यः सुस्नातो यो जपेत् समज्ञोदिते स्वस्थः मानसः रोगमुक्तो दीर्घायु सुखं पुष्टि च विन्दति।